यदि चैतन्ये मुकुर इव भावाश्चिदचितः समं भान्तिद्रव्ययजनिलसन्तोऽन्तरहितां जगत्साक्षी मार्गप्रकटनपरो भानुरिवयो महावीरस्वामी नयनपथगामी भवतु मे अताम्रं कमलयुगलं स्पन्दरहितं जनान् कोपापापायं प्रकटयति वाभ्यन्तरमपि स्फुटं मूर्तिर्यस्य प्रशमितमयी वातिविमला महावीरस्वामी नयनपथगामी भवतु मे नमन्नाकेन्द्राली मुकुटमणिभाजालजटिलम् लसत्पादाम्भोजद्वयमिह यदियं तनुभृतां भवज्वालाशान्त्यै प्रभवति जलं वा स्मृतमपि महावीरस्वामी नयनपथगामी भवतु मे यदर्चाभावेन प्रमुदितमनादर्दुरैः क्षणादासीत् स्वर्गी सुखनिधि लभन्ते सद्भक्ताः शिवसुखसमाजं किमुतदा महावीरस्वामी नयनपथगामी भवतु मे कनत्स्वर्णाभासोऽप्यपगततनुर्ज्ञाननिवहो विचित्रात्माप्येको नृपतिवरसिद्धार्थतनयः अजन्मापि श्रीमान् विगतभवरोगाद्भुतगतिः महावीरस्वामी नयनपथगामी भवतु मे यदि या वाग्गङ्गा विविधनयकल्लोलविमला बृहज्ञानां जगति जनतां या स्नपयति इदानीमप्येषा बुधजनमरालयपरिचितां महावीरस्वामी नयनपथगामी भवतु मे अनिर्वारुद्रेकस्त्रिभुवनजयी कामसुभटः कुमारावस्थायामपि निजबलादेन विजितः प्रशमपदराज्याय सजिनः महावीरस्वामी नयनपथगामी भवतु मे हामोहातङ्कप्रशमनपराकस्मिन् विष निरापेक्षो बन्धुर्विदितमहिमा शरण्य शरण्यः साधूनां भवभयभृतामुत्तमगुणो महावीरस्वामीन् पथगामी भवतु मे महावीराष्टकं स्तोत्रं भक्त्या भागेन्दुना कृतं य पठेच्छृणुया चापि स याति परमां गतिम्